इति त्वयि रसाकुलं रमितवल्लभे वल्लवाः कदापि पुरमम्बिकाकमितुरम्बिकाकानने समेत्य भवता समं निशि निषेव्य दिव्योत्सवं सुखं सुषुपुरग्रसिद्व्रजपमुग्रनागस्तदा समुन्मुखमथोन्मुखैरभिहतेऽपि तस्मिन् बलात् अमुञ्चति भवत्पदेऽन्यपति पाहि पाहीति तैः। तदा खलु पदा भवान् समुपगम्य पस्पर्शतं बभौ स च निजां तनुं समुपसाद्य वैद्याधरीं सुदर्शनधरप्रभो ननु सुदर्शनाख्योऽस्म्यहं मुनीन् क्वचिदपाहसं त इह मां व्यधुर्वाहसं भवत्पदसमर्पणादमलतां गतोऽस्मीत्यसौ स्तुवन्निजपदं ययौ व्रजपदं च गोपामुदा। कदापि खलु सीरिणा विहरति त्वयि स्त्रीजनैः जहारधनदानुगः स किल शङ्खचूडो बलाः अतिद्रुतमनुद्रुतस्त्वमथ मुक्तनारीजनं रुरोजितशिरोमणिं हलभृते च तस्या ददाह। दिनेषु च सुहृज्जनैः सह वनेषु लीलापरं मनोभवमनोहरं रसितवेणुनादामृतं भवन्तममरीदृशाममृतपारणादायिनं विचिन्त्य किमुनालपन् विरहतापिता गोपिकाः। भोजराजभृतकस्त्वथ कश्चित् कष्टदुष्टपथदृष्टिररिष्टः निष्ठुराकृतिरपष्ठुनिनादः तिष्ठते स्म भवते वृषरूपी शाक्वरोऽथ जगति धृतिहारी मूर्तिमेष बृहतीं प्रदधानः। पङ्क्तिमाशु परिघोर्ण्यपशूनां छन्दसां निधिमवाप भवन्तं तुङ्गशृङ्गमुखमाश्वमभियन्तं सङ्गृह्य रभसादभियन्तं भद्ररूपमपि दैत्यमभद्रं मर्दयन्न मदयः सुरलोकम्। चित्रमद्य भगवन् वृषघातात् सुस्थिराजनिवृषस्थितिरुर्व्यां वर्धते च वृषचेतसि भूयान् मोद इत्यभिनुतोऽसि सुरैस्त्वम् औक्षकाणि परिधावत दूरं वीक्ष्यतामयमिहोक्षविभेदि। इत्थमात्तहसितैः सह गोपैः गेहगस्त्वमववात पुरेश। श्रीकृष्णाय परब्रह्मणे नमः। नारायण अखिलगुरो भगवन्नमस्ते।